तस्य मध्ये महानग्निर्विश्वाक्षर्विश्वतो मुखः स्वग्रभुग्विभजन्तिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमदशायेनश्मयस्तस्य सन्तता सन्तापयति स्वतनमस्तकः तस्य मध्ये वह्निनिका अनीयोऽर्थाव्यवस्थितः नीलताजटमध्यस्थाद्विद्युल्लेखे विभास्वरा नीवारशोकवत्तन्वे पीताभास्वत्यनूपमा तस्याश्रिताया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् गणाम्बिकाय विद्महे महातपाय धीमहि तन्नो गौरी प्रचोदयात् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्त्यात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् नारायणाय विद्महे वासुदेवाय तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् वाग्देव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणीः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय तन्नो गरुडः प्रचोदयात् वैश्वानराय विद्महे धीमहि तन्नो अग्निः प्रचोदयात् विद्येश्वराय विद्महे धनधात्री च धीमहि तन्नो कुबेरः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगो हरतु मे पापं दूर्वा दुष्स्वप्ननाशने काण्डात् प्ररोहन्ते परडः परे येवानो दूर्वे प्रतनु सहस्रेण शतेन च या शतेन प्रतनोषु सहस्रेण विरोहसि तस्यास्ते देवेष्टके विधेम हविषा वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे अथैतं विष्णवे चुरुन्निर्वपदि यज्ञो वे विष्णुः यज्ञ एवान्ततः प्रतिष्ठते स्वत्र जुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति यो वेदादो स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतलेन स यः परः स महेश्वरः नारायणाय नमः सदाशिवाय नमः ब्रह्मभगवते नमः सर्वदेवताभ्यो नमः पार्वतीयोर्मन्त्रपुष्पान् वैदिकमन्त्रपुष्पाञ्जलिं समर्पयामि। इस स्थान पे परिक्रमा कीजिए, फिर उसके बाद सिर टेक के प्रणाम कीजिए। ओम पदे पदे या परिपूजके व्यासद्यो सुवेदादिफलं ददाति अहं सर्वपापक्षयेतुदां प्रदक्षिणान्ते परिदत्करोमि। ओम नमः। सिर टेक के प्रणाम कीजिए।